इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका कामना झाः। आदौ मुख्यवार्ताः। लोकसभानिर्वाचनस्य चतुर्थचरणाय शेषेभ्यश्च चरणेभ्यः नैर्वाचनिकप्रचाराभियानं तीव्रं जातम्। रक्षासचिवः गिरिधर अरमाने सबलं प्रत्यपादयत् यत् रक्षाक्षेत्रे आधारभूतसंरचनागतविकासाय देशाय आत्मनिर्भरता महत्त्वपूर्णा वर्तते। एयर इण्डिया एक्सप्रेस इत्यनया विमानसेवया स्ववरिष्ठचालकदलस्य 25 सदस्यानां सेवा निरस्तीकृता। केन्द्रीय अन्वेषण अभिकरणेन दिल्ल्याः राममनोहरलोहिया चिकित्सालये चिकित्सकीयप्रवञ्चनाम् उद्घाटयन् चिकित्सकद्वयं समेत्य 11 जनाः निगडिताः। अपि च क्रीडावार्तासु IPL इत्यस्यां क्रिकेट् प्रतिस्पर्धायाम् अद्य धर्मशालायां पञ्जाब किङ्ग्स् दलस्य प्रतिस्पर्धा रॉयल चैलेंजर्स् बेङ्गलूरु दलेन सह भविष्यति। अथ वार्ताः विस्तरेण। लोकसभानिर्वाचनस्य चतुर्थचरणाय शेषेभ्यश्च चरणेभ्यः नैर्वाचनिकप्रचाराभियानं तीव्रं जातम्। विविधराजनैतिकदलीयाः नेतारः जनसभाः मार्गप्रदर्शनानि च विदधति। चतुर्थचरणस्य मतदानम् अस्य मासस्य 13 दिनाङ्के 96 च आसनेभ्यः 10 राज्येषु एकस्मिन् केन्द्रशासितप्रदेशे च भविष्यति। 17% प्रत्याशिनः भाग्यनिर्णयः अपि अस्मिन्नेव चरणे सम्भाव्यते। चतुर्थचरणीयमतदान अवलोक्य प्रख्यातनेतारः निजप्रत्याशी समर्थने मतदानाय आवाहनं कुर्वन्ति। भाजपेति दलस्य वरिष्ठः नेता अमितशाह अद्य भोङ्गीरलोकसभाक्षेत्रं प्रति यास्यति। तत्र असौ दलप्रत्याशिनः डॉक्टर बूरा नरसय्यगौडस्य समर्थनाय प्रचारं करिष्यति। तत्रैव काङ्ग्रेस्दलनेता राहुल गान्धी अपि अद्य तेलङ्गानाराज्ये प्रचाराभियाने एकस्मिन् भागं भजिष्यति। अपि च हैदराबादनगरस्य बाह्यक्षेत्रे सरूरनगरे एकं सार्वजनिक उपवेशनं सम्बोधयिष्यति। BRS प्रमुखः तेलङ्गानायाः पूर्वमुख्यमन्त्री के चन्द्रशेखररावः अपि मार्गप्रदर्शनं विधास्यति। रक्षासचिवः गिरिधर अरमाने सबलं प्रत्यपादयत् यत् रक्षाक्षेत्रे आधारभूतसंरचनागत विकासाय आत्मनिर्भरता महत्त्वपूर्णा वर्तते। तेनोक्तं यत् देशः अस्मिन् क्षेत्रे पराश्रितः नैव भवितुं शक्यते। अद्य नवदिल्ल्यां रक्षा-अनुसन्धान-विकास-संघटनस्य राष्ट्रियसङ्गोष्ठ्याः प्रदर्शन्याश्च औद्घाटनिकसत्रं सम्बोधयन् असौ अकथयत् यत् आत्मनिर्भरता उद्घोषमात्रं नैव अपितु देशस्य आर्थिकविकासस्य महत्त्वपूर्णसत्रं वर्तते। आत्मनिर्भरतया संरचनागतविकासाय मूल्यराशिः अल्पो भविष्यति। यूक्रेनदेशाय अमेरिकादेशस्य विलम्बेन प्राप्तस्य साहाय्यस्य उद्धरणं प्रदत्त्वा श्री अरमानेः प्रोक्तवान् यत् विश्वस्य भूराजनीत्यां कमपि विश्वसनीयमित्रं नास्ति, अपि च देशः नराश्रितो भवेत् इति। असौ अत्रावसरे रक्षाक्षेत्राय नवाचार उन्नतप्रौद्योगिक्या निर्मित उपकरणानाम् आवश्यकताम् अपि कथितवान्। एयर इण्डिया एक्सप्रेस इत्यनया विमानसेवया स्ववरिष्ठचालकदलस्य 25 सदस्यानां सेवा निरस्तीकृता। पूर्वसूचनायाः अभावेन एतेषां सदस्यानाम् अवकाशगमनेन एयर इण्डिया एक्सप्रेस विमानसेवाः प्रभाविताः जाताः, येन हि साम्प्रतं यावत् 80 उड्डयनसेवाः बाधिताः जाताः। अद्यापि 85 उड्डयनानि निरस्तीकृतानि। अनेन कारणेन प्रभाविताः यात्रिणः प्रतिदानं स्वीकरिष्यन्ति।
उत वा अग्रिमतिथये यात्राविवरणं पुनः सुनिश्चित करिष्यति। अनया एयर इंडिया एक्सप्रेस विमानसेवया प्रोदीरितं यत् सम्प्रति अद्य संयोगिन्याः एयर इंडिया सेवायाः साहाय्येन 20 यात्रागतमार्गेषु 83,200 उड्डयनानां सञ्चालनं करिष्यति। संस्कृतवार्तायाः संस्करणम् इदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषे तन्त्रांशे अपि उपलब्धो भविष्यति। केन्द्रीय अन्वेषण अभिकरणेन दिल्ल्याः राममनोहरलोहिया चिकित्सालये चिकित्सकीय प्रवञ्चनाम् उद्घाटयन् चिकित्सकद्वयं समेत्य 11 जनाः निगडिताः। एतेषु निगडितजनेषु चिकित्सकीय उपकरणानाम् आपूर्तिकर्तृभिः मूल्यप्रदानस्य, पञ्जीकरणसौविध्यं प्रदानस्य, रोगिभ्यः अवैधरीत्या राशिग्रहणस्य, अनुचितचिकित्सकीयप्रमाणपत्रनिर्माणस्य च आरोपाः वर्तते। निर्वाचन आयोगेन लोकसभानिर्वाचनस्य मतदानाय दिल्ल्यां निवसतेभ्यः कश्मीरप्रदेशीय प्रवासिभ्यः राष्ट्रियराजधान्यां विभिन्नेषु स्थानेषु विशिष्टानि मतदातृकेन्द्राणि संस्थापितानि। एतानि केन्द्राणि कश्मीर रेजिडेंट कमीशन इत्यत्र कश्मीर किसान घर BR2 शालीमार बाग इत्यत्र अवार्चनिक इंटरनेशनल पब्लिक स्कूल पॉकेट F दिलशाद गार्डन इत्यत्र अपि अथ च अनेकेषु स्थलेषु संस्थापितानि। अद्य लोकसभानिर्वाचनस्य षष्ठचरणस्य नामाङ्कन प्रत्यावर्तनस्य अन्तिमः दिवसो वर्तते। अस्मिन् चरणे मई मासस्य 25 दिनाङ्के 6 राज्येषु केन्द्रशासितप्रदेशे च 57 आसनेभ्यः मतदानं भविष्यति। षष्ठचरणे दिल्लीनगरस्य सर्वेषु 7 आसनेषु, हरियाणा राज्यस्य 10 आसनेषु, उत्तरप्रदेशस्य 4 आसनेषु, बिहार पश्चिमबङ्गाल राज्ययोः 8 आसनेषु, ओडिशा राज्यस्य 6 आसनेषु, झारखण्ड राज्यस्य 4 आसनेषु च मतदानं भविष्यति। लोकसभानिर्वाचनस्य मतगणना जून मासस्य 4 दिनाङ्के भविष्यति। भारतस्य विदेशसचिवः विनय मोहन क्वात्रा अद्य प्रातः ढाकानगरे बाङ्ग्लादेशस्य प्रधानमन्त्रिणा शेख हसीना इत्यनया सह एकम् उपवेशनं विहितवान्। अत्रावसरे बाङ्ग्लादेशस्य विदेशमन्त्रिणा हसन महमूदेन सह अपि मेलनं कृतवान्। अवधेयं वर्तते यत् भारतीयविदेशसचिवः श्री क्वात्रा बाङ्ग्लादेशस्य 2 दिवसीय आधिकारिकयात्रायाम् अस्ति। असौ बुधवासरे सायङ्काले ढाकानगरं सम्प्राप्तवान्। अद्य एषः स्वकीयेन बाङ्ग्लादेशेन समकक्षेण मसूद बिन मोमेन इत्यनेन सह उपवेशनं करिष्यति। उपवेशनावधौ राजनीतिक सुरक्षा, जलव्यापार, निवेश, विद्युतापूर्ति, रक्षा इत्यादिषु विषयेषु चर्चा भविष्यति इति। IPL इत्यस्यां क्रिकेट प्रतिस्पर्धायाम् अद्य धर्मशालायां पंजाब किंग्स दलस्य प्रतिस्पर्धा रॉयल चैलेंजर्स बेंगलुरु दलेन सह भविष्यति। गतरात्रौ हैदराबादनगरे जातायां स्पर्धायां सनराइजर्स हैदराबाद दलं लखनऊ सुपर जायंट्स दलं 10 क्रीडकैः पराजितवत्। अथ मुख्यवार्ताः पुनः एकवारम्। लोकसभानिर्वाचनस्य चतुर्थचरणाय शेषेभ्यः चरणेभ्यः नैर्वाचनिक प्रचाराभियानं तीव्रं जातम्। रक्षासचिवः गिरिधर अरमाने सबलं प्रत्यपादयत् यत् रक्षाक्षेत्रे आधारभूतसंरचनागत विकासाय आत्मनिर्भरता महत्वपूर्णा वर्तते। एयर इंडिया एक्सप्रेस इत्यनया विमानसेवया स्ववरिष्ठचालकदलस्य 25 सदस्यानां सेवा निरस्तीकृता इति वार्ताः।